वेलकम टू ईपीजी पाठशाला। ईपीजी पाठशालायां सर्वेभ्यः हार्दं स्वागतं व्याहरामः। मम नाम जे रामकृष्णः इति तिरुपतिस्थ राष्ट्रीय संस्कृत विद्यापीठस्य व्याकरण विभागे आचार्योऽस्मि। सम्प्रति लघुशब्देन्दुशेखरे स्त्रीप्रत्यय प्रकरणम् अवीभाव प्रकरणं च समाश्रित्य यत् दशमं पत्रं प्रवर्तते तत्र स्त्रीप्रत्यय प्रकरणे अन्तर्वत्पतिवतोर्नुक् इत्यारभ्य सप्तानां सूत्राणाम् अर्थविचारः क्रियते अद्यतने पाठे। अस्य पाठस्य मुख्याः अंशाः प्रस्तावना, उपोद्घातः, ततः सूत्रसप्तकस्य विचारः। इमानि च सूत्राणि भवन्ति अन्तर्वत्पतिवतोर्नुक्, पत्युरुणो यज्ञसंयोगे, विभाषा सपूर्वस्य, नित्यं सपत्न्यादिषु, पूतक्रतोरैच, वृषाकप्यग्निकुसितकुसिदानाम् उदात्तः, मनोरौवा इति सप्तानां सूत्राणाम् अत्र अर्थविचारः करिष्यते। अतीते पाठे पुरुषात् प्रमाणे अन्यतरस्याम् ऊधसोनं बहुव्रीहेरोधसोङीष् दामहायनान्ताच्च नित्यं संज्ञा छन्दसोः केवलमामक इति षण्णां सूत्राणाम् अर्थविचारः कृतः। अन्ते पाठस्य सारश्च निरूपितः। अत्र अद्यतने पाठे पूर्वमुक्तया रीत्या अन्तर्वत्पतिवतोर्नुक्, पत्युरुणो यज्ञसंयोगे, विभाषा सपूर्वस्य, नित्यं सपत्न्यादिषु, पूतक्रतोरैच, वृषाकप्यग्निकुसितकुसिदानाम् उदात्तः, मनोरौवा इति सप्तानां सूत्राणाम् अर्थः विचारयिष्यते। आदौ अन्तर्वत्पतिवोर्नुक् इति सूत्रस्य लघुव्याख्यानम्। अष्टाध्याय्यां चतुर्थाध्यायस्य प्रथमे पादे 32तमं सूत्रमिदम् अन्तर्वत्पतिवतोर्नुक् इति। अन्तर्वत्पतिवतोः नुक् इति पदविभागः द्विपदं सूत्रमिदम्। अन्तर्वत् च पतिवत् च अन्तर्वत्पतिवतौ तयोः अन्तर्वत्पतिवतोः इति द्वन्द्वसमासः। एतयोः नुगागमः स्त्रियाम् इत्यर्थः। नुकि ङि तत्र भवति। नाम नुक् आगमः इत्युक्ते उकारककर्णमण्डलोपे नकारः तिष्ठति। नाम नकारान्तत्वात् ऋण्येभ्यो ङि। यथा उदाहरणार्थम् अन्तर्वत्नी, अन्तरस्ति अस्यां गर्भः इति। अत्र वस्तुतः गर्भिणी अन्तरस्ति अस्यां गर्भः इत्यस्मिन् अर्थे अन्तर्वत् इति शब्दः निपातितः। ततः नुक् आगमे सति अन्तर्वत्न् नान्तत्वात् ऋण्येभ्यो ङीप् अन्तर्वत्नी। एवं जीवद्भर्तृका इत्यस्मिन् अर्थे पतिवत् इति शब्दः निपातितः। अत्र नुगागमे पतिवत्न् ऋण्येभ्यो ङीप् पतिवत्नी। एतावत् अन्तर्वत्नी इति शब्दः गर्भिणी इत्यर्थे प्रयुज्यते। एवं पतिवत्नी इति शब्दः जीवद्भर्तृकाया स्त्री तस्मिन् अर्थे प्रयुज्यते। अत्र निपातनम् इत्युक्ते अन्तर्वत् इति शब्दः निपातितः, पतिवत् इति शब्दः निपातितः। किम् अत्र निपात्यते इति चेत् आद्ये नाम अन्तर्वत् शब्दे अप्राप्तः मतुपु अधिकरणे अर्थे निपात्यते। अत्र अर्थः कथमुक्तः? अन्तरस्ति अस्यां गर्भः इत्येवम् अधिकरणे अर्थे मतुप्रत्ययः निपातितः। वस्तुतः तदस्यास्त्यस्मिन्निति मतुपीति सूत्रेण प्रथमाविभक्त्यन्तात् अस्य अस्ति अस्मिन् इत्यस्ति तत्र तु अधिकरणे अर्थे मतुप्रत्ययः निपात्यते। द्वितीये नाम पतिवत्नी इत्यत्र तु अत्र मादुबुधायाश्च मतोर्वयवादिभ्यः इति सूत्रेण अप्राप्तं वत्वं नाम अप्राप्तः वकारादेशः अत्र विधीयते, तेन पतिवत्नी इति। एतदुभयभिन्ने अर्थे तु नाम गर्भिणी इत्यर्थे एव अन्तर्वत्नी इति शब्दस्य निपातः।
जीवद्भर्तृका इत्यस्मिन् अर्थे पतिपत्नी शब्दः निपात्यते। तदभावे तु नेदं निपातनं नायं नुगागमः तत्र क्रमेण अन्तः अस्ति अस्यां शालायां घटः इति वाक्यमेव तत्र भवति। नात्र मतु प्रत्ययः नापि नुगागमः न च ङी प्रत्ययः। अतः तत्र व्यस्तप्रयोगे एव भवति न मतुपु न नुगागमः नापि ङी। एवं जीवद्भर्तृका इत्यस्मिन्नेव अर्थे पतिपत्नी निपातः इत्युक्तम्। जीवद्भर्तृक भिन्ने अर्थे तु पतिमति इति वर्तते। अत्र पूर्वोक्तया रीत्या वकारस्य निपातनं वा एवं नुगागमो न भवति पतिमति। अत्र न नुगागमः नापि वत्वम्। उगितस्य सूत्रेण ङी प्रत्ययः भवति तेन पतिमति पृथिवी इत्यर्थः। अत्र शेखरकाराः प्रकृतिभागौ निपात्येते इत्युक्तम्। नुक् सन्नियोगेन इत्यर्थः। नाम यदा अन्तर्वत् इति निपातितः तदानीमेव नुक्, यदा पतिवत् इति निपातितः तदानीमेव नुक्। नाम नुगभावे निपातनं नास्ति, नुक् सन्नियोगेन इति भावः। मतुबिति वत्वन्तु मादुबधाय कुत्र अन्तर्वत्नी इत्यत्र केवलं मतुप्रत्ययः एव निपात्यते। वकारस्तु नाम वकारादेशस्तु न निपात्यते। कुतः इत्युक्ते आवश्यकता नास्ति। मादुबधायाश्च उदोरोयादिभ्यः सूत्रेण तत्र वकारादेशः सिद्ध्यति इति शेखरकाराणाम् आशयः। एतावता अन्तर्वत्पत्योत्तरसूत्रस्य व्याख्यानं सम्पन्नं। पत्युर्नो यज्ञसंयोगे इति सूत्रस्य लघुव्याख्यानं। पत्युः नः यज्ञसंयोगे त्रिपदं सूत्रमिदम्। अष्टाध्याय्यां चतुर्थाध्यायस्य प्रथमे पादे 33तममिदं सूत्रं पत्युर्नो यज्ञसंयोगे इति। यज्ञसंयोगे इत्यत्र यज्ञेन संयोगः यज्ञसंयोगः तस्मिन् यज्ञसंयोगे इति। एवं स्थिते अत्र स्त्रियाम् इति सूत्रम् अधिक्रियते। तथा च पत्युः इत्युक्ते पतिशब्दस्य नकारादेशः स्यात् यज्ञेन सम्बन्धे इत्यर्थः। पत्युर्नो यज्ञसंयोगे पत्युः नाम पतिशब्दस्य नः नकारादेशः भवति कदा यज्ञेन सम्बन्धे इति। अयञ्च नकारादेशः कुत्र भवति इत्युक्ते अलोन्त्यस्य इति सूत्रानुसारं पतिशब्दे अन्त्यस्य इकारस्य स्थाने प्रवर्तते। उदाहरणं वसिष्ठस्य पत्नी इति। अत्र वस्तुतः पति इति प्रातिपदिकं प्रकृतसूत्रेण पत्युर्नो यज्ञसंयोगित सूत्रेण इकारस्य स्थाने नकारादेशः सम्पन्नः पतृ इति जातम्। अनन्तरं नान्तत्वात् ङीपि कृते सति पत्नी वसिष्ठस्य पत्नी इति। इकारस्य स्थाने यदा नकारः सम्पन्नः नान्तत्वात् ऋण्येभ्यो ङी। अत्र यज्ञसंयोगे इत्युक्तं। कोऽर्थः इत्युक्ते प्रकृते वसिष्ठस्य पत्नी इत्यत्र वसिष्ठकर्तृकयज्ञस्य फलभोक्त्री इति। नाम वसिष्ठकर्तृकः यः यज्ञः तस्य यज्ञस्य आचरणे यत् फलं लभ्यते तत् फलं सा अपि भुङ्क्ते इत्यर्थः। तदेव वसिष्ठस्य पत्नी अरुन्धती इत्यर्थः। अत्र शेखरकाराः यज्ञेन सम्बन्धे इति मूलं नाम स्त्रियाः इत्यर्थः। यत्र स्त्रियाः यज्ञेन सम्बन्धो भवति। कथं यज्ञेन सम्बन्धः इत्युक्ते दम्पत्योः सहाधिकारात्। अत्र केवलं पुरुषः एव यज्ञम् अनुष्ठातुं न प्रभवति, स्त्री अपि तत्र पार्श्वे भवेत्, नाम पत्नी अपि पार्श्वे भवेत् इति। अतः यत्र स्त्रियाः यज्ञेन सम्बन्धो भवति तदानीम् अत्र नकारादेशः भवति। एवं स्थिते यज्ञेन सूत्रं कथं वर्तते यज्ञसंयोगे इति वर्तते। अत्र संयोगपदं सम्बन्धस्य उपलक्षणं नाम यज्ञेन सम्बन्धे सति इत्यर्थः। यतोहि यज्ञस्तु क्रिया भवति, क्रियया संयोगः कथम् इत्युक्ते अत्र संयोगशब्दः सम्बन्धोपलक्षणत्वेन स्वीक्रियते। सम्बन्धश्च कोऽसौ सम्बन्धः इत्युक्ते यज्ञफलप्रतियोगिक ऐश्वर्यवत्वं। नाम यज्ञस्य आचरणेन यद् ऐश्वर्यं प्राप्यते तद्वत्वं। तदाह
तत्कर्तृकफलभोक्त्री इति मूलम्। यज्ञसंयोगे इत्यस्य पत्यौ भ्रमवारणाय स्त्रियाः इत्युक्तम्। संयोगपदं सम्बन्धोपलक्षणं सम्बन्धस्य यज्ञफलप्रतियोगिकस्वामिवत्वम् ऐश्वर्यवत्वं नाम स्वामिवत्वम् इत्यर्थः। एतावता इदं सूत्रं सम्पन्नं पत्युर्नो यज्ञसंयोगे इति। अनन्तरं विभाषा सपूर्वस्य। विभाषा सपूर्वस्य इति पदविभागः द्विपदं सूत्रमिदम्। अष्टाध्याय्यां चतुर्थाध्यायस्य प्रथमे पादे 34तममिदं सूत्रं विभाषा सपूर्वस्य इति। पूर्वेण सहितः सपूर्वः तस्य सपूर्वस्य इति विग्रहः। अत्र ज्ञाप्रातिपदिकात् एवं स्त्रियां तथा अनुपसर्जनस्य इति सूत्रत्रयम् अधिक्रियते। पत्युर्नो यज्ञसंयोगे इति सूत्रात् पत्युः इति पदं न इति च पदम् अनवर्तते। प्रातिपदिकविशेषणं भवति पत्युः इति। तेन येन विधिस्तदन्तस्य सूत्रानुसारेण तदन्तविधिर्भवति। तथा च पतिशब्दान्तस्य सपूर्वस्य प्रातिपदिकस्य वा नकारादेशः इत्यर्थः लभ्यते। यथा गृहस्य पतिः इत्यर्थे गृहपत्नी इति विकल्पे विभाषा इत्युक्तम्। अत्र गृहस्य पतिः इत्यस्मिन् अर्थे षष्ठी तत्पुरुषे समासे गृहपति अयं पतिशब्दः कीदृशः वर्तते? सपूर्वः। नाम गृह इति शब्दः पूर्वं वर्तते इति हेतोः विकल्पेन नकारादेशे कृते गृहपत्नोरन्येभ्यो गृहपत्नी। यदा तु अयं नकारादेशः नास्ति ङेवपि न प्रवर्तते गृहपतिः इति रूपम्। बहुव्रीः अपि इदं सूत्रं प्रवर्तते। यथा दृढपत्नी नाम दृढः पतिः यस्याः सा दृढपत्नी पक्षे दृढपतिः। अत्र नाम तदन्तेपि इदं भवति। एवमेव वृषलः पतिः यस्याः सा इति बहुव्रीः अपि अयं नकारादेशः प्रवर्तते। ङेप् च भवति वृषलपत्नी अनयोरुभयोरभौ वृषलपतिः इति। अत्र शेखरकाराः विभाषा सपूर्वस्य। सः शब्दः विद्यमानवाची पूर्वशब्दः अवयववाची। कुत्र? सपूर्वस्य इत्यत्र सः शब्दस्य स्थाने स आदेशः जातः। सः इति शब्दः विद्यमानवाची पूर्वशब्दः अवयववाची। नाम यत्र पूर्वम् अवयवः कश्चित् विद्यमानः भवति इत्यर्थः। कथम् इत्युक्ते व्याख्यानात्। तत्र केवलपतिशब्दस्य विद्यमानपूर्वावयवत्वासम्भवात् अव्यभिचाराच्च पदिशब्देन तदन्तं गृह्यते इत्याह पदिशब्दान्तस्य इति। न पत्युः विशेषणम् इति मूलम्। सपूर्वस्य इत्यनेन पत्यन्तस्य गृह्यमाणत्वात् इति भावः। बहवः वृषलपतयः यस्याः इति कर्मधारयोत्तरपदबहुव्रीहौ वारणाय इहार्थोऽपि अनुपसर्जनपदसम्बन्धः इत्यन्ये। बहुव्रीहौ इति उपसर्जनोपलक्षणं तेन पतिम् अतिक्रान्ता अतिपत्नी इत्यपि इति नागेशोपाध्यायानां पङ्क्तयः। विवरणं पश्यामः। अत्र अहो प्रश्ने वितर्के च सहसा कल्य इष्यते विद्यमाने च सादृश्ययौगपद्यसमृद्धिषु इति मेदिनीकोशः। सः इति अव्ययं साकल्यम् इत्यर्थे विद्यमाने अर्थे सादृश्ये अर्थे यौगपद्ये अर्थे समृद्धिः इत्यस्मिन्श्च अर्थे सः इति अव्ययं प्रयुज्यते इति। अनेन प्रकृतेऽपि विभाषा सपूर्वस्य इति सूत्रे सः शब्दः विद्यमानवाची नागेशोपाध्यायैः उक्तम्। अतः विद्यमानवाचित्वे किं प्रमाणम् इत्युक्ते मेदिनीकोशः अत्र प्रमाणं भवति। सः इत्युक्ते विद्यमानः पूर्वावयवः यस्य सः सपूर्वः तस्य सपूर्वस्य। तेन नाम यत्र पतिशब्दः पूर्वावयवः कश्चन पूर्वं भवति तदानीमेव तेन केवले पतिशब्दे तु न भवति इति। अत्र प्रश्नः सपूर्वस्य इति सूत्रे वर्तते। सपूर्वग्रहणसामर्थ्यात् तदन्तविधिः इति मास्तु। भवद्भिः किमुक्तं नागेशोपाध्यायैः सपूर्वग्रहणसामर्थ्यात् तदन्तविधिः इति। कुतः?
यतो हि शूद्रा च महत्पूर्वा जाति इति वार्तिके अमहत्पूर्वग्रहणेन तदन्तविधिर्ज्ञापित एव पूर्वमुक्तम्। अतः ग्रहणवता नियमेन तदन्तविधिर्नास्ति इति वक्तुं न शक्यते। इदानीं जाग्रते श्रूयतां शूद्रा च महत्पूर्वा जातिः इति वार्तिके अमहत्पूर्वग्रहणेन स्त्रीप्रत्ययप्रकरणे तदन्तविधिरस्ति। अत्रापि तदन्तविधिर्भवति। नैव भोः, अत्र विभाषासुपुरसूत्रे ग्रहणवता प्रातिकेन तदन्तविधिर्नास्ति इति तत्र तदन्तविधिर्निषिद्धः इति चेत् भोः सा परिभाषा अत्र न प्रवर्तते। कुतः इत्युक्ते प्रत्ययमात्रग्रहणविषयिणी सा परिभाषा। अतः प्रत्ययविधिविषयकत्वात् केवलं प्रत्ययविधिः यत्र तत्रैव प्रकृते तु न प्रवर्तते। अतः सपूर्वस्य इति पदस्य अभावेपि वृषलपत्नी इति सिद्ध्यति। भवताम् आशयः इत्युक्ते वृषलपत्नी इत्यादिषु सपूर्वस्थलेषु पतिशब्दस्य यत्र सपूर्वत्वं तदानीं सिद्ध्यर्थं सपूर्वस्य मास्तु, यतोहि अमहत्पूर्वग्रहण तदन्तर्ज्ञापित एव तेनैव सिद्ध्यति। एवञ्च सूत्रे सपूर्वस्य इति पदं किमर्थम् इति प्रश्नः। अत्र समाधानमुच्यते, भोः सपूर्वस्य इति पदस्य अभावे केवलं विभाषा इति वर्तते चेत् अनुपसर्जनादिति अधिकृतं वर्तते। पत्युरेव विशेषणं स्यात् गृह्यमाणविशेषणत्वात्। पूर्वमुक्तम् अनुपसर्जनादि गृह्यमाणविशेषणं। तेन दृढपत्नी इति बहुव्रीहो नाम दृढः पतिः यस्याः सा इत्यादौ बहुव्रीहि समासे आदेशः न स्यात्। कुतः इत्युक्ते पदिशब्दार्थस्य तत्र अप्राधान्यात्। सपूर्वस्य इत्युक्ते तु तदन्तस्य विशेषणं सामर्थ्यात्। एनम् अंशं मनसि निधाय शेखरकारैः उक्तं सपूर्वस्य इत्यनेन पत्यन्तस्य गृह्यमाणत्वात् इति भावः इति शेखरकारैः उक्तम्। एवं स्थिते अत्र बहुवृषलपतिशब्दः इति कश्चन शब्दः। बहुवृषलपति, वृषलश्चासौ पतिश्च वृषलपतिः, अथवा वृषलाश्च ते पतयश्च वृषलपतयः। बहवः वृषलपतयः यस्याः सा बहुवृषलपति इत्यस्मिन्नर्थे नकारादेशः प्राप्तः। सपूर्वत्वं वर्तते। नादेशवारणाय इहापि अनुपसर्जनपदसम्बन्धः भवति। अत एव बहुवृषलपतिशब्दे तत्र इदं न भवति इति अन्ये वदन्ति। एवं स्थिते तेन बहुव्रीहौ अपि इति मूलं। बहुव्रीहौ अपि अयं नकारादेशः सिद्ध्यति इति। नाम अत्र बहुव्रीहौ इत्येव नास्ति, उपसर्जनस्य इदं लक्षणम्। अत एव अतिपत्नी, अतिपत्नी इत्यत्र पतिम् अतिक्रान्त, अत्र वस्तुतः बहुव्रीहि समासः नास्ति, किन्तु अत्यादेः क्रान्ताद्यर्थे द्वितीयया इति वार्तिकेन अत्र प्रादिसमासः। प्रादिसमासेऽपि अयं नादेशतः तेन बहुव्रीहः अपि इति मूलं यद् वर्तते तत्र बहुव्रीहि इति पदम् उपलक्षणम् उपसर्जनस्यापि इत्यर्थः। अनन्तरम् अत्र शेखरकाराः व्यस्ते इति विभाषासपूर्वस्य इत्यत्र यज्ञसंयोगे इति न सम्बध्यते। भाष्ये कथं तुषजगस्य पत्नी इति व्यस्ते एव प्रश्नात् वृषलत्वेन यज्ञसंयोगाभावात् पूर्वेण अप्राप्तेः सपूर्वत्वाभावाच्च एतदप्राप्तेः इति भावः। उपचारादिति पाणिग्रहणाश्रयणादिति भावः। यद्वेति इदं प्रौढ्या तत्प्रकृतिकर्तृत्वेपि दृढमाना भावात्। पूर्वसूत्रे यज्ञसंयोगे इति तु वृषलस्य पतिः स्त्री इति प्रयोगसाधनार्थं। सपूर्वस्य किम् इति अवयववाची पूर्वशब्दः किमर्थः इति प्रश्नः। गवां पतिरिति स्वामिनी इत्यर्थः। अयमाशयः। अत्र सपूर्वशब्दः समासपूर्वावयवे रूढः विभाषासपूर्वस्य इति। वृषलस्य पत्नी इति व्यस्ते कथं नकारः। विभाषासपूर्वस्य इत्युक्ते
पूर्वशब्दः समासपूर्वमेव रूढः। अतः वृषलस्य पत्नी इति व्यस्ते कथं नकारादेशः इति एकः प्रश्नः। किञ्च अत्र यज्ञसंयोगे इति न सम्बध्यते। भोः यज्ञसम्बन्धे इत्यनवर्तते, तेन अत्र भवति इति न। कुतः इत्युक्ते अत एव भाष्ये नाम अस्मिन् सूत्रे यज्ञसम्बन्धी इति पदं न सम्बध्यते इत्यत्र प्रमाणं प्रदर्श्यते। भाष्ये किमुक्तं विभाषासुपरसूत्रे भाष्ये एवमपि तुषजकस्य पत्नी न सिद्ध्यति। तुषजकस्य पत्नी इति प्रयोगः वर्तते, नाम व्यस्ते शङ्का कृता। नाम तुषजकः इत्युक्ते कस्यचन शूद्रस्य नाम इदं। त्रैवर्णिकानामेव सभार्याणां यज्ञे अधिकारः शूद्रस्य इति कैयटः। तुषजको नाम नायं त्रैवर्णिकः। अतः एतावत् किं जातं, यज्ञेन सम्बन्धो नास्ति, अतः पत्नी इत्यत्र नकारः कथम् इति। आशयः कः इत्युक्ते यज्ञसम्बन्धाभावात् पूर्वसूत्रेण नास्ति पत्रिणो यज्ञस्य यज्ञे। भवतु विभाषासुपरसूत्रेण वदामः इत्युक्ते अत्र व्यस्तप्रयोगः अस्ति कथम् इति। एवञ्च वृषलत्वेन यज्ञसम्बन्धाभावात् पूर्वसूत्रेण नकारादेशो न, सपूर्वत्वाभावात् प्रकृतसूत्रेणापि नकारादेशः कर्तुं न शक्यते। किन्तु वृषलस्य पत्नी इति प्रयोगस्तु श्रूयते, कथमिदम् इति प्रश्नः। समाधानमुक्तं पत्नीव पत्नीत्युपचारात् इति कौमुदी। नाम पाणिग्रहणाश्रयणात् इत्यर्थः। यथा वसिष्ठस्य पत्नी इत्यत्र व्यस्तेऽपि तत्र भवति, नाम तत्र यज्ञसम्बन्धः वर्तते। पत्नीव पत्नी सा यथा पाणिग्रहणाश्रयणेन पत्नी इति पदं प्राप्तवती, तद्वत् अत्रापि इत्यवरीत्या पाणिग्रहणाश्रयणात् उपचारः इत्युक्ते आरोपः अत्र क्रियते इति हेतोः अत्र अयं प्रयोगः साधयितुं शक्यते। अत्र नागेशाशयः अनया रीत्या वृषलस्य पत्नी इत्यत्र उपचारात् नकारः साधितः दीक्ष्यतैः। इदं सम्यगेव। उपचारः इत्युक्ते पाणिग्रहणाश्रयेण रूप व्यवहारः, तत्र आरोपः अत्र क्रियते इति। एवं स्थिते दीक्षितैः अन्यदेव समाधानम् उक्तं। किं तत् समाधानं? यद्वा आचारक्विबन्तात् कर्तरिक्विपु इति। तत्र नागेशोपाध्यायाः नाङ्गीकुर्वन्ति। कुतः इत्युक्ते इदं प्रौढ्य इत्यारभ्य तत् निराकुर्वन्ति। कुतः इत्युक्ते भाष्ये किमुक्तं, कुत्र वृषलस्य पत्नी तुषजकस्य पत्नी इत्युक्ते उपमानात् सिद्धं पत्नीव पत्नी इत्युपचारात् इति समाहितं। तावदेव भाष्यकारैः उक्तम्। उपमानात् सिद्धं नाम उपचारात् सिद्धम् इत्यर्थः, पत्नीव पत्नी इत्युपचारात् इति। न तु भाष्यकारैः आचारक्विबन्तात् इति तत्र नोक्तम्। आचारक्विबन्धं कर्तृक्विबन्तानाम् इति नोक्तम्। अतः भाष्य अनुक्तं यद्वा आचारक्विबन्तात् कर्तरिक्विपि यदुक्तं तत् दीक्षितमहाशयानां न युज्यते इति निराकरणं जातम्। एवं स्थिते सपूर्वस्य इति कथनेन गवां पतिः इत्यत्र इदं सूत्रं नाम अयं नकारादेशः न प्रवर्तते। अत्र पतिः नाम स्वामिनी इत्यर्थः। तत्र पूर्वत् पाणिग्रहण सम्बन्धमूलिका इति तत्र नास्ति। एतावता विभाषासुपरसूत्रार्थः सम्पन्नः। नित्यं सपत्न्यादिषु, नित्यं सपत्न्यादिषु इति पदविभागः द्विपदं सूत्रमिदं। समानः पतिः यस्याः सा सपत्नी, सपत्नी आदिः येषु ते सपत्न्यादयः, तेषु सपत्न्यादिषु इति। अष्टाध्याय्यां चतुर्थाध्यायस्य प्रथमे पादे 35तममिदं सूत्रं नित्यं सपत्न्यादिषु इति। अत्र संख्याव्यादेर्ङीप् इति सूत्रात् ङीप् इति पदम् अनुवर्तते। समानः पतिः यस्याः सा सपत्नी। ततः पुनः बहुरिः। विभाषासपूर्वस्य सूत्रेण प्राप्तस्य नकारादेशस्य अपवादः अयं, नाम नित्यम् अत्र नकारादेशो भवति। एवं समान इति शब्दस्य स्थाने
सादेशोऽपि नाम समानः पतिः यस्याः सा इति विग्रहवाक्यमुच्यते। समानशब्दस्य स्थाने सादेशविधानार्थं किमपि सूत्रं नास्ति, अतः सादेशोऽपि निपातनात् इति। सपत्नी एकपत्नी इत्यादौ गृहपत्नी इत्यादौ विकल्पतया प्राप्तः ङीप्। यथा गृहस्य पतिः गृहपत्नी पूर्वमुक्तं, गृहपत्नी गृहपतिः, तद्रीत्या समानः पतिः यस्याः सा, एकः पतिः यस्याः सा इत्यत्रापि प्राप्ते तद्बाधनेन नित्यतया ङीपः विधानार्थमिदं सूत्रम्। अत्र शेखरकारः निपात्यते इति, नाम समानशब्दस्य सादेशः निपात्यते। तेन च उदात्तसादेशस्यैव प्रवृत्त्या सपत्नी शब्दस्य आद्युदात्तत्वमपि सिद्धं, किंच समानस्वामिक स्त्री विशेषस्यैव रूढ्या बोधनार्थं ङीप् नकार विशिष्टोच्चारणम्। अतएव समानस्वामिक दासी भूम्यादौ सपतिः इत्येव समानत्वञ्च एकस्यैव तत्तत् पत्नी संबंधेन भेदमारोप्य बोध्यम्। मुख्यसादृश्यवत् पतिकासु तु न तथा प्रयोग इष्यते इति प्रकृतसूत्रसम्बद्धतया शेखरकारैः उक्तम्। अयमाशयः सपत्न्यादिगणे समान एक वीर इत्यादयः शब्दाः पठिताः। तत्र आद्यः शब्दः भवति समाना इति। अतः सूत्रं कथं भवेत्? नित्यं समानादिषु इति भवेत्। किन्तु तथा नोक्तम्। इदानीं यथा सर्वादीन सर्वनामानि इति सूत्रम्, गणे सर्वशब्दः आदौ वर्तते, अतः सर्वादीनि इत्युक्तम्। एवं गर्गादिभ्यो गर्गादिगणे गर्गशब्दः आदौ वर्तते, एवम् अदृश्यानन्तरे बिदादिभ्यो अयं बिदशब्दः आदौ वर्तते, अतः सर्वत्रापि गणे यः शब्दः आदौ भवति तं शब्दं स्वीकृत्यैव सूत्रकारैः तथा उच्यते, यथा पूर्वोक्तरीत्या गर्गादिभ्यो अयम् इत्येवम् आदिषु। प्रकृते सपत्न्यादिगणे वस्तुतः सपत्नी तत्र मध्ये क्वचित् वर्तते, समानशब्द आदौ वर्तते हेतोः नित्यं समानादिषु इत्येव सूत्रं पठनीयं किल इति चेत् सपत्न्यादिषु इति पठनेन अत्र समानस्य सादेशोऽपि निपात्यते। अन्यथा प्रयोगे प्राप्ते अन्यथा प्रयोगकरणं, नाम नित्यं समानादिषु इति पठनीये नित्यं सपत्न्यादिषु इति पठनेन किमत्र ज्ञाप्यते, किं बोध्यते इत्युक्ते अत्र सपत्नी शब्दे समान शब्दस्य स्थाने स इत्यादेश निपात्यते इति। तेन नाम एवं सादेशस्य निपातनेन इत्यर्थः। अनन्तरं समान शब्दः ग्रामादिषु पठितः, तेन किं भवति? ग्रामादीनाञ्च इति सूत्रेण समान शब्दः आद्युदात्तः भवति, तत् स्थानिकः सादेशोऽपि आद्युदात्त एव, अतः सपत्नी शब्दः आद्युदात्तः इति अर्थः। अत्र प्रश्नः अर्धमात्रालाघवानुरोधेन पुत्रोत्सवं मन्यन्ते वैयाकरणाः इति। तर्हि अत्र सपत्न्यादिषु इति कथनापेक्षया यतो हि नकारादेशः अत्र विधीयते, सपत्यादिषु नाम नकारः त्यज्यतां, सपत्यादिषु इत्येव पठ्यताम् इति चेत् समाधानम् उच्यते समानस्वामिक स्त्री विशेषस्यैव रूढ्या बोधनार्थं ङीप् नकारोच्चारणं। सपत्नी इत्यत्र नकारः ङीप् च किमर्थम् उच्चारितः इत्युक्ते अयं कश्चन विशिष्टः शब्दः। सपत्नी कथं? समानस्वामिक स्त्री विशेषस्य नाम समानः स्वामी यासां स्त्रीणाम् इति बोधनार्थं, अर्थविशेषस्य बोधनार्थम् अत्र ङीप् नकारयोः उच्चारणं कृतं। तेन समानस्वामिकायां दास्यां वा भूम्यां वा सपतिः इत्येव, नाम एका दासी भवति, बहूनां स्वामिनां सकाशे सा कार्यं करोति। तत्र तु रूढः पूर्वं यः शब्दोक्तः तद्रीत्या नास्ति इति हेतोः न नकारादेश नाब्गीप् सपतिः इत्येव भवति। अत्र प्रश्नः समानः पतिः यस्याः सा सपत्नी इति विग्रहो दर्शितः। सादृश्यं भेदघटितं, सादृश्यं नाम किं? प्रायः नाम स्थूलतः मया उच्यते
तद्भिन्नत्वे सति तद्गत भूयो धर्मोत्वं नायं वैयाकरण सिद्धान्तत्वेन स्वीकरणीयः प्रकृते स्थूलतः तर्हि सादृश्यम् इत्युक्ते अवश्यं भेदः भवेत् एतावत् वक्तुं शक्यते सादृश्यं नाम सर्वदा भेदघटितमेव अतः एकस्मिन् कथं तत् सम्भवः भेदः इत्युक्ते अवश्यं तत्र अवरतः द्वयोर्मध्ये भेदः भवति अवरतः तर्हि एकस्मिन् कथं भेदः इति चेत् समाधानं उच्यते एकस्यैव तत्तत्पत्नी सम्बन्धेन भेदः आरोप्यते भवदुक्तरीत्या भेदः अनेकनिष्ठा किन्तु एकस्मिन्नपि अत्र भेदः कथम् इत्युक्ते तत्तत्पत्नी सम्बन्धेन भेदः अत्र आरोप्यते इत्यर्थः नाम पत्नीगतस्य परस्परप्रतियोगिकभेदस्य तत्तत् सम्बन्धात् तत्र आरोपः क्रियते इति मुख्यसादृश्यवत् पतिकासु तु सपतिः इत्येव प्रयोगः भवति न तु सपत्नी इति प्रयोगः नाम यत्र आरोपः क्रियते नाम परस्परप्रतियोगिकभेदस्य यत्र आरोपः तत्रैव सपत्नी इति मुख्यसादृश्यवत् प्रतिकासु स्त्रीषु तु सपतिः इत्येव भवति एतावता एतत् सूत्रार्थः सम्पन्नः पूतक्रतो रैच पूतक्रतोः ऐ च त्रिपदं सूत्रमिदम् अष्टाध्याय्यां चतुर्थाध्यायस्य प्रथमे पादे षट्त्रिंशत्तममिदं सूत्रं पूतक्रतो रैच इति अत्र च इति शब्देन सूत्रे च शब्देन संख्याव्यादेर्ङीप् इति सूत्रात् ङीप् अनुवर्तते पूतकृतशब्दात् ङीप् स्यात् ऐकारः अन्तादेशश्च इति सूत्रार्थः भवति यथा पूतक्रतायी पूतकृत इति शब्दः ङीप् प्रत्ययः क्रियते अनेन सूत्रेण उकारस्य स्थाने ऐकारादेशेन पूतक्रत् ऐ पूतक्रतै इ एचोयोः सूत्रेण आय् आदेशे पूतक्रतायि इति पूतक्रतुः नाम इन्द्रः तस्य पत्नी इत्यर्थः पूतक्रतायि नाम इन्द्रस्य पत्नी इत्यर्थः एवं स्थिते यया तु कर्तवः पूताः सा पूतक्रतुः इति नाम या तु स्त्री स्वयं क्रतून् आचरति तत्र तु पूतक्रतुः इत्येव भवति यतोहि पूतक्रतोः रैच इति कुत्र भवति इत्युक्ते पतिसम्बन्धः यत्र वर्तते तत्रैव तस्य पत्नी इति पूर्वमुक्तं यया तु स्वतः कृतः क्रतुः तत्र तु पूतक्रतुः इत्येव भवति तत्र न ङी प्रत्ययः नापि ऐकार आदेशः अनन्तरं वृषा कप्यग्नि कुसित कुसिदानाम् उदात्तः इति सूत्रस्य लघुव्याख्यानं वृषा कप्यग्नि कुसित कुसिदानाम् उदात्तः द्विपदं सूत्रमिदं वृषा कपिश्च अग्निश्च कुसितश्च कुसिदश्च वृषा कप्यग्नि कुसित कुसिदाः तेषां वृषा कप्यग्नि कुसित कुसिदानाम् इति द्वन्द्वसमासः अत्रापि संख्याव्यादेर्ङीप् इति सूत्रात् ङीप् इति पदम् अनुवर्तते पूतक्रतोरैच इति सूत्रात् ऐ इति पदम् अनुवर्तते तथा च वृषाकप्यादीनां चतुर्णाम् उदात्तः ऐ आदेशः भवति ङीप् च भवति इति यथा वृषाकपायी इत्युदाहरणं वृषाकपायी श्रीगौर्योः इत्यमरः वृषाकपायी इति शब्दस्य अर्थः कः इत्युक्ते हरो विष्णुर्वृषा कपिः इति नानार्थवर्गः वृषा कपि इति शब्देन हरः नाम शिवः गृह्यते विष्णुश्च गृह्यते तयोर्द्वयोः नाम हरस्य पत्नी वृषा कपायी एवं विष्णोः पत्नी वृषा कपायी नाम श्रीः गौरी कथमित्युक्ते विष्णोः पत्नी भवति चेत् श्री इति शिवस्य पत्नी भवति चेत् गौरी इत्येवं रीत्या वृषाकपायी इति शब्दः उभयोरपि वाचकः भवति एवम् अग्नेः स्त्री अग्नायी अथाग्नायी स्वाहा च हुतभुक्प्रिया इत्यमर्कोशः नाम अग्नायी इत्युक्ते अग्नेः स्त्री इत्यर्थः नाम अनेन सूत्रेण अग्निशब्दात् ङी प्रत्यये कृते इकारस्य स्थाने ऐकारादेशे कृते अग्नि इ आयादेशे अग्नायी इति एवं कुसित कुसिद इति द्वौ शब्दौ जनपदवाचकौ तत्र स्त्रियां कुसितायी कुसिदायी इत्येवं रीत्या अत्र ङीप् ऐकारादेशः भवति कुसितै इ आयादेशे कुसितायी एवं कुसिदै इ आयादेशे कुसिदायी इति रूपं सिद्ध्यति एवं मनोरौवा
इति सूत्रस्य लघुव्याख्यानं मनोः औ वा इति पदविभागः त्रिपदमसूत्रमिदम् अष्टाध्याय्यां चतुर्थाध्यायस्य प्रथमे पादे 38तममिदं सूत्रं मनोरौवा इति संख्याव्यादर्गीपितसूत्रादर्गीपिति पदं वर्तते वृषाकब्जकुस्तकुसदानवदायसूत्र उदात्त इति पदं च अनुवर्तते एवं स्थिते वा इत्युक्तं वा इत्यनेन पक्षे विकल्पेन अयम् औकारादेशः पक्षे पूतकर्तोरै च इत्यतः ऐ इत्यपि अनुवर्तते तेन सूत्रार्थयं भवति मनुशब्दस्य औकारः अन्तादेशः स्यात् उदात्तः ऐकारश्च वा ताभ्यां संयोगशिष्टः ङीप् च इति तथा च मनुशब्दात् ङीप् प्रत्यये प्रकृतसूत्रेण उकारस्य स्थाने औकारादेशे मनौ इ आवादेशे मनावि इति एवम् अत्र वा इति कथनेन ऐकारः तत्र अनुवर्तते इत्युक्तं तेन मनै इ मनायि इत्येवं रीत्या रूपं भवति तथा च मनोहस्ते इत्यस्मिन् अर्थे मनावि मनायि मनोः अत्र शेखरकारः शेखरकारैः किं कृतमत्र इत्युक्ते पूतकर्तोरै च वृषाक्यप्यज्ञकुस्यकुसदानाम् उदात्तः मनोरव इति त्रयाणां सूत्राणां मेलनेन केवलमत्र पङ्क्तिद्वयेन त्रयेण अर्थः लिखितः कथं त्रिसूत्री इति इयं त्रिसूत्री पुंयोगे एव इष्यते इति कौमुदी अत्र वाक्यचतुष्टयं त्रिसूत्री वस्तुतः त्रिसूत्री इति पदं दीक्षितस्य वर्तते व्याख्यानादिति भावः नाम इमानि त्रीणि सूत्राणि स्त्रियामेव प्रवर्तन्ते इति कथमित्युक्ते व्याख्यानात् इति संयोगशिष्टः इति तेन तदभावे ङीमपि न यदा ऐकारः औकारस्य प्रवर्तते तदानीमेव ङी प्रत्ययः तदभावे तु ङीप्ना त्रिसूत्री नाम पूतकर्तोरै च वृषाकप्यज्ञकुस्यकुसदानाम् उदात्तः मनोरव इति त्रयाणां सूत्राणां समाहार त्रिसूत्री पुंयोगे एव इष्यते व्याख्यानात् इत्युक्तम् अत्र किं व्याख्यानम् इत्युक्ते वार्तिकम् इति पूर्वमुक्तं पूतकर्त्वादीनां पुंयोगप्रकरणे वचनं पूतकर्त्वादीनां नाम पूतकर्तोरै च इत्यादिनं पुंयोगप्रकरणे वचनं पुंयोगे एव इमानि सूत्राणि प्रवर्तन्ते इति यदा पुंयोगात् स्त्रियां पूतकर्त्वादयः तदा अयं विधिः इति कैयटः यदा पुंयोगात् स्त्रियां पूतकर्त्वादयः पूर्वमुक्तं पूतक्रतायी इत्युक्ते इन्द्रसम्बन्धः तत्र पुरुषसम्बन्धः तत्र वर्तते या तु स्वयमेव यागम् अनुतिष्ठति तदानीं तु पूतक्रतुः इत्येव इत्यतः यदा पुंयोगात् स्त्रियां पूतकर्त्वादयः तदा अयं विधिः इति कैयटः अनया रीत्या अस्मिन् पाठे अन्तर्वत्पत्त्यौ तोर्णुक् पत्युर्णो यज्ञसंयोगे विभाषा सपूर्वस्य नित्यं सपत्न्यादिषु पूतकर्तोरै च वृषाकप्यज्ञकुसिदानाम् उदात्तः मनोरौवा इति सप्तानां सूत्राणाम् अर्थः विस्तरेण कृतः इति शम्